नमस्ते समृद्धि वार्ता श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। काश्मीर राज्ये पहलगाम ग्रामे 26 पर्यटकानां मृत्युविषये आतङ्कवादिभिः स्वीकृतं पाकिस्तान राष्ट्रसाहाय्यं सुव्यक्ते सति भारतराष्ट्रमपि तीक्ष्णप्रतिक्रियामार्गम् आविष्करोति। भारते आगन्तुं पाकिस्तानजनानां प्रतिरोधं कृतं। नयतन्त्रविच्छेदं भागिकरूपेण स्थगितं च। पञ्जाब देशस्य अतिर्तिप्रदेशः वाग अट्टारीरीत्या बन्धितः। करजलव्योमसङ्घान् सुसज्जं कर्तुं निश्चयं चकारच्छ। भारतराष्ट्रमागताः पाकिस्तानपौराः द्विदिनाभ्यन्तरे राज्यात् बहिर्गमनार्थम् आदिशत्। केरळराज्यस्य प्रमुख ब्लॉगर उद यूट्यूबर मुकेश एम नायर महोदयं रक्षिपुरुषः पोक्सो केस आरोपितवन्तः। रील्स इति संविधानस्य पश्चात्तले बालिकाम् अर्धनग्नां कृत्वा छायाचित्राणि चलचित्राणि च स्वीकृतम्। अतः परम् अस्याः स्वकार्य भागेषु सः स्पृष्टवान् इति बालिकायाः मातापितरौ रक्षिपुरुषकेन्द्रे आरोपितवन्तौ। धन्यवादः।